ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भूवादयो धातवः भूवादयो धातवः स्तनाद्यन्ता धातवः सनाद्यन्ता धातवः धात्वा देहे शहसः धात्वा धात्वादेशः नो नः नो नः इदितो नुं धातोः इदितो नुं धातोः ऋथयुद्धातोः ऋतयिधातोः उपधायाश्च उपधायाश्च उदोष्ट्यपूर्वस्य उदोष्ट्यपूर्वस्य ऋवोरुपधाया दीर्घ ऋवोरुपधाया दीर्घः हलि च हलि च उपधायां च उपधायां च प्रत्ययः परश्च परश्च आद्युदात्तश्च आद्युदात्तश्च धातोरेकाचो हलादे ह्रियः समभिहारेयम् धातोरेकाचो हलादेया समाभिहारेयम् धातोः लस्य सिप्तस्त विप्पस्मस्त आतां च तास् आतां द्वम् इट् वगि मगिन् आतां च आतां ध्वम् वहि महि आतां च तास् आतां द्वम् इट् इड् जष्टं कृत्वा इड् वगि मगिन् तिंशित् सार्वधातुकम् आर्धधातुकम् शेषः लिच्
लिच्च लिच्च लिङ्गाशिषि लिङ्गाशिषि लः परस्मैपदम् लः लः परस्मैपदम् परस्मैपदम् तहानावात्मनेपदम् तनात्मनेपदम् लिङ्गस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः लिङ्गस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तान्येकवचन द्विवचन बहुवचनान्येकशः तान्येकवचन द्विवचन बहुवचनान्येकशः बहुषु बहुवचनम् बहुषु बहुवचनम् द्वेखयोर्द्विवचनैकवचने द्वेकयोर्द्विवचनैकवचने विभक्तिश्च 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 युष्मद्विपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्विपदे समानाधिकरणे स्थानिन्यपि मध्यमः मध्यमः अस्मद्युत्तमः अस्मत्तमः शेषे प्रथमः शेषे प्रथमः अनुदातङ्गित आत्मनेपदम् अनुदातनित आत्मनेपदम् आत्मनेपदम् भावकर्मणोः भावकर्मणोः पूर्ववत्सनः पूर्ववत्सनः आम् प्रत्यवत् क्रियोनुप्रयोगस्य आम् प्रत्ययस्य स्वरितनितःकर्तृभिप्राये क्रियाफले स्वरितनितकर्तृभिप्राये क्रियाफले क्रियाफले निचश्च निचश्च शेषात् कर्तरि परस्मैपदम् शेषात् कर्तरि परस्मैपदम् लः कर्मणि च भावे च कर्मकेभ्यः लः कर्मणि च भावे च कर्मकेभ्यः तिङन्त प्रक्रियाणां प्रवेश पूर्वं काश्चन संज्ञाः तेषाम् अर्थः संज्ञाविषये दृष्ट्वा अनन्तरं तिङन्तप्रक्रियां प्रवेशः भवति। एतदेव सामान्य प्रक्रिया। सामान्येन प्रथमं संज्ञाविषये ज्ञानं प्राप्य अनन्तरं प्रक्रियाविषये। संज्ञाज्ञानं विना प्रक्रिया ज्ञानं कथं भवति? न भवति। अतः एव प्रथमं संज्ञा। के संज्ञाः वर्तन्ते प्रत्येकं विषये, तिङन्तप्रक्रिया भवतु अथवा सुबन्तप्रक्रिया भवतु, तदितप्रक्रिया वा कृदन्तप्रक्रिया वा, कापि प्रक्रिया भवतु, प्रथमं संज्ञाज्ञानं। तत्र प्रक्रियायां ये शब्दाः प्रयुज्यन्ते तेषां ज्ञानं प्राप्य तदनन्तरमेव प्रक्रियाप्रवेशः भवति। तदा सन्धिविषये संहिता इति ज्ञात्वा परसन्निकर्षः संहिता इति ज्ञात्वा अनन्तरं तत्रापि संहिताविषये संहिता इति परसन्निकर्षः संहिता। तत्रापि स्थानी कः, आदेशः इत्युक्ते कः इति ज्ञात्वा प्रत्याहारः
कः कथं प्रत्याहाराणां निर्माणः क्रियते इति ज्ञात्वा एव सन्धि यथा सन्धि प्रवेशम् अस्माभिः सन्धि प्रवेशः अस्माभिः कृतः तद्वदेव अत्रापि धातुः इति इत्युक्ते कः धातुः कतिविधाः धातवः कुत्र वर्तन्ते धातोः विभजनं कथं भवति यथा परस्मैपदी आत्मनेपदी धातोः ये प्रत्ययः भवति प्रत्ययः इत्युक्ते कः कति प्रत्ययाः के प्रत्ययाः सन्ति केभ्यः भवन्ति कस्मिन् अर्थे भवति प्रत्ययाः भवन्ति धातोः धातुभ्यः अतः संज्ञा संज्ञा प्रक्रिया संज्ञा विषयः प्रथमः अनन्तरं प्रक्रिया भवति अस्माभिः गतवर्गे पूर्वतन वर्गपर्यन्तं बहूनां संज्ञानां ज्ञानं प्राप्तवन्तः धातवः आतिदेशिक उपदेशिक प्रत्ययज्ञानमपि प्रत्ययः कुत्र भवति लकारः इत्युक्ते कः कति विधाः लकाराः भवन्ति तिङ् प्रत्ययाः के धातोः ये प्रत्ययाः भवन्ति कथं तेषां विभजनं भवति सार्वधातुकप्रत्ययः आर्धधातुकप्रत्ययः इति के लकाराः यद्यपि पाणिनिमहर्षिणा न उक्तः तथापि ज्ञायन्ते सार्वधातुकलकाराः आर्धधातुकलकाराः के लकाराः सार्वधातुकलकाराः के लकाराः तद्वत् आर्धधातुकलकाराः इति संज्ञाविषयम् एव वयं पश्यन्तः आस्म इदानीमपि अत्रापि अद्य कक्षायामपि गतवर्गे प्रथमपुरुषः इत्युक्ते कः तदपि संज्ञा प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः एकवचनं द्विवचनं बहुवचनम् एताः अपि संज्ञाः एव तिङन्तविषये अपि एते संज्ञाः प्रयुज्यन्ते सुबन्तविषये अपि तिङन्त सुबन्तयोः मध्ये एताः संज्ञाः समानाः विभक्तिसंज्ञा अपि विभक्तिश्च सूत्रमस्ति यथा सुप्रत्ययः विभक्तिसंज्ञा अस्ति तद्वत् तिङ् प्रत्ययानामपि विभक्तिसंज्ञा अस्ति विभक्तिः इति संज्ञा पाणिनि सूत्रपाठे प्रथम अध्यायद्वये इत्युक्ते प्रथम अध्याये द्वितीय अध्याये इत्युक्ते अष्टपादेषु संज्ञायाः ये संज्ञाः वर्तन्ते अथवा प्रयुज्यन्ते व्याकरणविषये ते सर्वे तत्र उक्ताः सन्ति प्रथमाध्याये द्वितीय अध्याये संज्ञाः तथा परिभाषाः अपि यथा तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मादिति उत्तरस्य अलोन्त्यस्य इति अलोन्त्यस्य अनेकांश सर्वस्य ङिच्च इति परिभाषाः अपि तत्र वर्तन्ते
अध्यायस्य चतुर्थ पादः आकर्णरात् एका संज्ञा संज्ञाधिकारः एव। तत्र विशेषतः उक्तम् अस्ति प्रथमाध्यायस्य चतुर्थपादतः आरभ्य द्वितीय आकडारात् द्वितीय अध्यायस्य द्वितीयपादपर्यन्तं द्वितीय अध्यायस्य प्रथमपादस्य तथा द्वितीयपादस्य विषयः समासः। तो समासप्रक्रियापर्यन्तम् इत्युक्ते त्रिषु पादेषु एकसंज्ञाधिकरणत्वव्याप्तिः अस्ति। समासः अपि संज्ञा एव। बहुविधाः समासाः सन्ति। कर्मधारयः, तत्पुरुषः इति एते सर्वे तत्र वर्तन्ते। एताः सर्वाः संज्ञाः एव। परस्मैपदप्रत्ययाः के, आत्मनेपदप्रत्ययाः के इति अस्माभिः सम्यक् ज्ञानं प्राप्तम्। तिङः स्त्रीणि त्रीणि चिन्तयामि, तत् दृष्टं किल? न, बहुषु बहुवचनं द्वेकयोर् द्विवचनैकवचने। एतत् चिन्तयामि गतवर्गे दृष्टम्। अद्य एतत् द्रष्टव्यं किल? आं जी। न 14101 25 and 26 तिङः स्त्रीणि त्रीणि प्रथम मध्यम उत्तमः। इदानीं 14101 तिङः सन्धिविच्छेदं कृत्वा तिङः त्रीणि त्रीणि प्रथम मध्यम उत्तमः। प्रथम मध्यम उत्तमः गुणसन्धि प्रथम मध्यमोत्तमाः इति इतरेत्वरद्वन्द्वसमासः। प्रथमश्च मध्यमश्च उत्तमश्च प्रथम मध्यमोत्तमाः। तिङः तिङ् इति प्रत्याहारादिरन्तेन सहेता इति प्रत्याहारनिर्माणसूत्रेण तिङ् प्रत्याहारः भवति। तत्र 18 प्रत्ययाः सन्ति। तेषां नाम न तु सर्वेषां तिङः तिङः इति 3 ए ग्रुप ऑफ 3। प्रथम मध्यम उत्तमः। तिङ् प्रत्ययेषु ये प्रत्ययाः वर्तन्ते तत्र प्रथमत्रयं मध्यमपुरुषः, प्रथमपुरुषः। द्वितीयत्रयं मध्यमपुरुषः। तृतीयत्रयम् उत्तमपुरुषाः इति। तद्वदेव आत्मनेपदप्रत्ययानामपि। आत्मनेपदेषु तत्र प्रथमत्रयं प्रथमपुरुषाः, द्वितीयत्रयं मध्यमपुरुषाः, तृतीयत्रयम् उत्तमपुरुषाः इति संज्ञा दीयते। तेन तिप् प्रत्ययस्य का संज्ञा भवति? प्रथमपुरुषः। किं वचनं भवति तद् दृष्टं गतवर्गे। एकत्वे विवक्षिते एकवचनप्रत्ययः भवति। एकवचनं धातोः। इदानीं गणेशजी पठतु। विच्छेदः अनन्तरम् अधिकारः, अनुवृत्तिसहितं वृत्तयः। पदच्छेदः तिङः। अत्र गणेश महोदय अत्र वदतु। पदच्छेदः इति पदम् अस्ति, तस्य विभजनं सन्धि विच्छेदं कृत्वा रूपं किं? पदच्छेदः। पदच्छेदः इति समासः। समासे संहिता नित्या भवति। समास विग्रह वाक्यं किं? पदच्छेदः। कोऽपि पदस्य वदतु। पदस्य छेदः। पदस्य छेदः पदच्छेदः। कुतः चकारः आगच्छति? पदच्छेदः इति
तुक्कागमकं सन्ति। तुक्कागम पद इति अन्ते ह्रस्वः अस्ति। चे चकारः परः भवति। चे च सूत्रमस्ति किल। चे Yes. च अनन्तरं दीर्घात् पदान्ताद् वा। यदि पदान्ते दीर्घः वर्णः अस्ति तत्र तुक् आगमः विकल्पेन भवति, किन्तु अत्र पद इति ह्रस्वः एव, तुक् आगमः भवति एव। तुक् आगमः अवश्यं भवति। तुक् आगमं कृत्वा अनन्तरं श्चुत्वं कृत्वा ककारस्य चकारादेशः पदच्छेदः। कुत्र अस्ति सूत्रं? त्रिपाद्याम् अस्ति। न तु त्रिपाद्यां। कथं? 61 ओके 70 संहितायाम् अधिकारे वर्तते। 61 सन्धि संहिता एव किल। संहित ओके संहितायाम् अधिकारे चे च चकारे परे ह्रस्वस्य 73 तुक् पदान्ताद्वा दीर्घात् पदान्ताद्वा तत्र अस्ति पदच्छेदः। चे च सूत्रेण चकारे परे वृक्षच्छाया तत्रापि तत्र पदान्ते पदान्ताद् वा इति अस्ति, तेन विकल्पेन भवति। क्षम्यताम्, पदान्ताद् वा इति सूत्रेण विकल्पेन भवति। पदान्ताद् वा पदान्ते यदि ह्रस्वकारः अस्ति तस्मात् परः चकारः भवति तर्हि तुक्कागमः वा इति उक्तमस्ति किल, अतः विकल्पेन भवति। अतः पदच्छेदः अथवा पदच्छेदः पदान्ताद् वा विकल्पेन भवति। दीर्घात् पदात् पश्यामः किम् उक्तमस्ति इति। 61 पदान्त दीर्घ 61 only chakara will take tukkagama option. Okay, let me check. If it is hrasva only 76 या यदि दीर्घवर्णः अस्ति तर्हि तुक्कागमः विकल्पेन भवति। पदान्त दीर्घात् पदान्ताद् अनुवृत्तिसहितं दीर्घः पदान्तः। यथा गायत्री छन्दः इति महात्म्ये वर्तते। अत्र लक्ष्मी छाया अथवा लक्ष्मी छाया अत्र दीर्घ ह्रस्वः तु तत्र उक्तम् अस्ति। दीर्घात् दीर्घस्वरस्य चकारे प्रयसन् भवतु। ह्रस्वस्य चकारे परे अत्र तेन एव तुक्कागमः भवति पदच्छेदः। उदाहरणार्थम् अत्र स्वच्छाया इति सन्धि। स्वस्य छाया स्वच्छाया चे च सूत्रमेव एकरूपमेव। स्वच्छाया सन्धि संहितायाम् अवश्यं भवति एव, एकरूपमेव। क्षम्यताम्, न तु विकल्पेन। विकल्पः तु दीर्घस्वरस्य यदि पदान्ते दीर्घस्वरः अस्ति तत्र विकल्पेन तुक्कागमः भवति चकारे परे। ह्रस्वस्य विषये अवश्यं भवति एव। स्वच्छाया भवतु। किं सूत्रं? 14101 पदस्य छेदः पदच्छेदः पदानां छेदः अथवा पठतु मनस्वी। तिङः षष्ठी एकवचनं, त्रीणि प्रथमा बहुवचनं, त्रीणि प्रथमा बहुवचनं, प्रथम मध्यम उत्तमाः प्रथमा बहुवचनम्। अनुवृत्तिः नास्ति। अधिकारः आकडारात् एका संज्ञा 141। अनुवृत्तिसहितं सूत्रं तिङः त्रीणि त्रीणि प्रथम मध्यम उत्तमाः।
सूत्रप्रकारः संज्ञासूत्रम् उत्तमसंज्ञा संज्ञासूत्रं for प्रथमसंज्ञा and संज्ञासूत्रं for मध्यमसंज्ञा also. तिङ् प्रत्ययाः त्रीणि त्रीणि क्रमेण प्रथम मध्यम उत्तम संज्ञकाः भवन्ति. प्रत्याहारः तिङ् तिङ् तिप्तस्जि सिप्तस्थ मिप्वस्मस् त आतां झ थास् आतां ध्वम् इट् वहि महिम्. So 3, 4, 78. अनेन सूत्रेण ये 18 तिङ्प्रत्ययाः पठ्यन्ते तेषां त्रिसङ्ख्यात्मक समूहेन क्रमेण प्रथम मध्यम उत्तम एतादृशं संज्ञा विधीयन्ते इति अस्य सूत्रस्य आशयः. एतद् विभाजनम् इत्थं भवति. स्पष्टमेव किल. त्रीणि त्रीणि क्रमेण in order, groups of 3 successively in order, group of 3 3 take the संज्ञा प्रथम मध्यम उत्तमाः. So तिप्तस्जि इति आदिस्थाः त्रयः प्रत्ययाः प्रथमः इति संज्ञा स्वीकुर्वन्ति. सिप्तस्थ इति अग्रिमाः त्रयः प्रत्ययाः मध्यमः इति संज्ञां स्वीकुर्वन्ति. मिप्वस्मस् इति अग्रिमाः त्रयः प्रत्ययाः उत्तमः इति संज्ञां स्वीकुर्वन्ति. त आतां झ इति अग्रिमाः त्रयः प्रत्ययाः पुनः प्रथमः इति संज्ञां स्वीकुर्वन्ति. थास् आथां ध्वम् इति अग्रिमाः त्रयः प्रत्ययाः पुनः मध्यमः इति संज्ञां स्वीकुर्वन्ति. इट् वहि महि इति अन्तिमाः त्रयः प्रत्ययाः पुनः उत्तमः इति संज्ञां स्वीकुर्वन्ति. The sign of each group. वदतु अत्र एताः संज्ञाः प्रथमः मध्यमः उत्तमः तिङन्तविषये एव भवति वा? न सुबन्तविषये एव किल. सुबन्तविषये प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति तत्र पुरुषवचनानुसारं प्रत्ययाः न भवन्ति. तत्र अस्ति मध्यमपुरुषः इत्युक्ते युष्मशब्दः एकः एव शब्दरूपाणि. उत्तमपुरुषः इत्युक्ते अस्मत् एकः एव शब्दः अस्ति. एतद्द्वयं वर्जयित्वा अन्ये ये शब्दाः वर्तते सर्वे प्रथमपुरुषाः एव. अहं न अस्मि, भवान् अपि नास्ति, त्वमपि न असि. अस्मद् युष्मद् वर्जयित्वा ये शब्दाः वर्तन्ते ते सर्वे प्रथमाः एव. अन्याः प्रथमाः एव. रामः भवतु रमा भवतु सर्वे. अतः तत्र सुबन्तविषये यद्यपि प्रथम मध्यम उत्तमाः इति संज्ञाः न दृश्यन्ते तथापि तत्र ज्ञातुं शक्यते. तत्र अस्मद् शब्दः एकः एव शब्दः उत्तम पुरुष विषये एकः एव शब्दः वर्तते अस्मत् शब्दः. तद्वदेव मध्यमपुरुषे एकः एव शब्दः युष्मशब्दः. शेषाः सर्वे प्रथमपुरुषविषये. अतः प्रथम मध्यम उत्तमः इति तिङन्तानां ये त्रीणि न तु सुबन्तानां तत्र किम् अस्ति? वचनमस्ति. एकवचनं द्विवचनं बहुवचनं विभक्तिसंज्ञाः सन्ति. प्रथमा विभक्तिः द्वितीया विभक्तिः इति. किन्तु प्रथमपुरुषः तदर्थमेव अस्माभिः स्मर्यते किम्? यथा उदाहरणार्थं खादति तत्र विथिन् स्क्वयर् पेरेन्थिसिस् अस्माभिः तत्र न्यूमरेटर् किम् अस्ति?
पुरुषः डिनोमिनेटर वचनम वचन सुबंत विषये न्यूमरेटर विभक्ति डिनोमिनेटर वचनम वचनम वचनं। किल यस पठतु अनेन प्रकारेण परस्मैपदिसंज्ञकप्रत्ययानां परस्मैपदसंज्ञकप्रत्ययानां त्रयः विभागाः तथा आत्मनेपदसंज्ञकप्रत्ययानाम् अपि त्रयः विभागाः जायन्ते। एतेषाम् एव भाष्ये तदनुषङ्गेन व्याकरणे सर्वत्र एव पुरुषाः इत्यनेन निर्देशः कृतः अस्ति। एतदपि स्पष्टमेव किल अंशः भाष्ये इत्युक्ते महाभाष्ये पुरुषाः इति शब्देन निर्देशः कृतः भाष्ये तदनुषङ्गेन व्याकरणे सर्वत्र अनुषङ्ग connected to that in all the vyakarana sarvatra in all places by the word purushaha iti this alone is denoted but this prathama madhyama uttama purushaha eva प्रकृतसूत्रेण पठितानां संज्ञानां पाठितानां पाठितानां संज्ञानाम् उपयोगः प्रकृतसूत्रेण पाठिताः तिस्रः संज्ञाः सूत्रपाठे केवलं पञ्चशेषु स्थलेषु एव प्रयुक्ताः सन्ति। पंचशेषु इत्युक्ते किम् पंचश प्लस येषु that is सप्तमी विभक्ति बहुवचनम पंचसु एव अथवा षट्सु कथं पंचशेषु भवति One, two. समास कथं समास अपि पंचशेषु प्रकृतसूत्रेण पाठिताः तिस्रः संज्ञाः सूत्रपाठे पंचसु स्थलेषु एव प्रयुक्ताः सन्ति इति वक्तव्यम् पंचसु स्थलेषु किन्तु पंचश प्लस like that sandhi no सन्धि न भवति न 5-6 places samasa panch plus षट् तत्र समासः 5-6 place in 5-6 places it happens it's a compound between the numbers we have seen some examples samasa tatra I forgot panchasheshu is numbers sankhya samasah 5-6 places only 1 and 2 Shad, how does it become she? something happens and it must be like that I'll check that it happens so 5-6 places 1 or 2 places so we say like that we have seen the combination of the numbers in compounds okay please continue लुटः प्रथमस्य डारौ रसः that is 2485 तथा च शेषे प्रथमः that is 14108
इत्येतयोः सूत्रयोः प्रथमः इति संज्ञा प्रयुक्ता अस्ति। युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः 14105 अस्मिन् सूत्रे मध्यमः इति संज्ञा प्रयुक्ता अस्ति। प्रहासे च मन्योपपदे मन्योतेरुत्तम एकवच्च 14106 then अस्मद्युत्तमः अस्मद्युत्तमः U is not okay, missed out. अस्मद्युत्तमः अस्मद्युत्तमः, that is 14106 स उत्तमस्य 3498 नलुत्तमो वा, that is 7191 तथा च आडुत्तमस्य पिच्च, that is 3492 एतेषु सूत्रेषु उत्तमः इति संज्ञा प्रयुक्ता अस्ति। Ting pratyaya when grouped into groups of 3 or sequential pratama madhyama. Kashika. काशिका तिङोष्टादश प्रत्ययाः नव परस्मैपदसंज्ञकाः नवात्मनेपदसंज्ञकाः। तत्र परस्मैपदेषु त्रयस्त्रिकाः यथाक्रमं प्रथममध्यमोत्तमसंज्ञा भवन्ति। आत्मनेपदेष्यपि तत्र स्त्रिकाः प्रथममध्यमोत्तमसंज्ञा पदेशपि त्रयस्त्रिकाः। त्रिकः इत्युक्ते ग्रूप ऑफ 3 यथा पंचकम चतुष्टयम अष्टकम नवकम दशकम ग्रुप ऑफ 3 त्रिकम ओके। आत्मनेपदेषु अपि त्रयस्त्रिकाः प्रथममध्यमोत्तमसंज्ञा भवन्ति। संज्ञाः भवन्ति इति सन्धि विच्छेदं कुर्मः। संज्ञाः भवन्ति। तिप्तस्जि इति प्रथमः, सिप्तस्थ इति मध्यमः, मिप्वस्मस् इत्युत्तमः। आत्मनेपदेषु त आथां झ इति प्रथमः, थास् आथां ध्वम् इति मध्यमः, इट् वहि महि इत्युत्तमः। प्रथममध्यमोत्तमप्रदेशाः शेषे प्रथमः, that is 14108 इत्येवम् आदयः। एतदपि स्पष्टमेव। 18 प्रत्ययाः नव परस्मैपदसंज्ञकाः नव आत्मनेपदसंज्ञकाः भवन्ति। भवतु परस्मैपदेषु त्रयः ग्रुप ऑफ 3 त्रयस्त्रिकाः ग्रुप ऑफ 3 यथाक्रमं क्रमेण प्रथम मध्यम उत्तम संज्ञाः भवन्ति। तद्वत् आत्मनेपदेषु अपि भवति। भवतु धन्यवादः। रमेश्वरी पश्यतु पंच शब्दस्य किं प्रातिपदिकम्? पंचन् नकारान्त। तस्य रूपं पंच पंच पंचभिः पंचभ्यः नित्य बहुवचनं। पंचभिः पंचभ्यः पंचानां पंचसु षष् इति प्रातिपदिकं। तस्य रूपं षट् अथवा षड्। षट् द्वितीयाविभक्ति नित्यबहुवचनमेव। षड्भ्यः षण्णां षष्टि षट्सु। इदानीं पंच
पंच च षट् च इतरेतर द्वंद्व समास रूपम कथं भवति पंच अलौकिक विग्रह पंचन प्लस सु तद्वत् षष् प्लस सु इतरेतर द्वंद्व समासः कृत्वा अस्य किं नाम प्रातिपदिकम् किल Yes. सुपोधातु प्रातिपदिकयोः लुक् तेन प्रत्ययानां लोपः सुप्रत्ययानां लोपः भवति लोपं कृत्वा पञ्चन् यद्यपि प्रत्ययानां लोपः भवति तथापि पदसंज्ञा अपि वर्तते Okay. पदानां समूहस्य नाम प्रातिपदिकम् तस्मात् परः प्रातिपदिकम् प्रत्ययः भवति सु औजस् इत्यादयः किल अत्र पञ्चन् इति पदसंज्ञा अपि अस्ति नकपदान्ते किमस्ति नकारः लोपः प्रातिपदिकान्तस्य तेन लोपः अतः पञ्चषष् भवति अत्र पञ्चषष् अत्र चिन्तयामि टच् प्रत्ययः भवति इति कोऽपि समासान्त प्रत्ययः भवति प्रथमं समास पञ्चषष् इति रूपम् अनन्तरं चिन्तयामि टच् प्रत्ययः कोऽपि समासान्त प्रत्ययः भवति तेन रूपं पञ्चशश भवति यथा रामशब्दवत् षष्ठी सप्तमी व्यक्ति बहुवचन रूपं राम रामेषु क्षम्यतां न किमुक्तं शश् अस्ति भवतु शकारः Shasha only we will get तत्र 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 अस्य तेन न तु समासान्तप्रत्ययः द्रष्टव्यं किं भवति इति तत्र पञ्चषष् अस्ति चकारस्य चिन्तयामि तत्र लोपः भवति केन सूत्रेण केनापि सूत्रेण भवतु पञ्चश इति रूपं पञ्चश तत् द्रष्टव्यं स्मृतवान् बहुवचनरूपं पञ्चश इति प्रातिपदिकं रामशब्दवत् रामेषु पञ्चशेषु इति रूपम् चकारः समासान्तप्रकरणे द्रष्टव्यं तत्र शकारस्य संख्याधिकारे तत्र वर्तते संख्या इति अस्ति चिन्तयामि अन्ते सूत्रपाठे पंचम अध्याये चिन्तयामि तत्र शकारस्य कः भवति तेन पञ्चश इति रूपम् तत्र संख्यासु पूर्वस्य संख्या नंबर्स तेन भवति तेन भवति इति चिन्तनीयं संख्या संख्या व्यादेः तेन किं भवति द्रष्टव्यं किं सूत्रम् इति यद्यपि भवतु संख्यावाचिनः प्रातिपदिकात् परिमाणो प्रथमषष्टिमिताभिगं प्रत्ययः भवति तेषु पंच एव पंचकाः त्रिकम् ए ग्रुप ऑफ थ्री संघः पंचपरिमाणस्य पंचकः संघः अत्र एव अस्ति
संशयम् अपरन्तो तदेव षष्टिकाः षष्टित्रयेण द्रष्टव्यं कथं भवति इति तेन सूत्रेण पञ्चषकारस्य लोपः भवति लोपं कृत्वा पञ्चश इति प्रातिपदिकं तेन पञ्चश पञ्चशेषु अतः पञ्च च षट् च तेन भवति चिन्तयामि तत्र का प्रत्ययः भवति का प्रत्ययः कुत्र अस्ति इति द्रष्टव्यं का प्रत्ययः अन्ते अस्ति सूत्रपाठे समास कप् प्रत्ययः का प्रत्ययः भवतु किन्तु पञ्चशेषु शुद्धं पदमेव तद्वत् एकं च द्वे च तत्र भवति रूपम् एकं च 1 or 2 तत्र रूपम् एकश्च द्वौ च तत्र किमपि न भवति चिन्तयामि एक द्वौ एव अथवा 2 or 3 द्वौ च त्रयः च द्वित्रिषु इति रूपं द्वौ त्रयः द्वित्रिषु तद्वत् पञ्चश पञ्च च षट् च पञ्चश इति तत्र भवति रूपम् इतरेतर द्वन्द्वसमासः तेन पञ्चश इति रूपम् पञ्चश इत्युक्ते 5 or 6 पञ्चशेषु 5 or 6 I'll check what is the what happens then but this is a valid one only no doubt about that about 14101 इदानीं Kshamyatam ji. That Samskrita Vyakaranam in that site he has given Shat Sanyayam Shatbhyo Luk. Shatbhyo Luk. Okay, the Shat, yes, very good. Ityanena Shatbhyaha Shatbhyaha Luk. We have seen Shatbhyaha Luk. Shatbhyaha Luk we have seen in Subanta. That connect, forgot that. Shatbhyaha Luk. Just Shasoho. Shatbhyaha Luk. Shat Sanyaka Tangat Parasya. Just Shas Pratyasya Pratyanam Luk Bhavati. Tera Shash. Okay. Then Tasmat Panchan Shash iti Ubhayoho Jasaha Luk Bhavati. Panchan Jas plus Shash Jas. That's okay. That already we have seen. Shadbhyaha Luk. Shadbhyaha ye supratyah bhavati Luk bhavati. Atah eva shash shat bhavati. Atava shad. That's fine. But in a compound, that we have to check. In compound, something happens. That shash, tatra shakarasya lopaha bhavati. Okay, something happens in the case of compound. Then let's check the compound rules. I'll check. Okay. So 14101. Kashika spashtameva. सिद्धान्तकौमुदी सिंहः उभयोः इत्युक्ते कयोः उभयोः पदयोः त्रयस्त्रिकाः ग्रुप ऑफ 3 क्रमात् एतत् संज्ञाः स्युः उभयोः इत्युक्ते परस्मैपद आत्मनेपद प्रत्ययोः किल सिद्धान्तकौमुदी लघुसिद्धान्तकौमुदी तदपि
लघुसिद्धान्तकौमुदीनां वृत्तिः अपि सिद्धान्ति समानमेव सिद्धान्तकौमुदीवत् तिङः उभयोः पदयोः त्रिकाः क्रमात् एतत् संज्ञा स्युः। अनन्तरं 1-4 किमस्ति 1-4 102 एव तानि एकवचन द्विवचन बहुवचनानि अनेकशः कामेश्वरी भवति पठतु। तान् एकवचन द्विवचन बहुवचनान् एकशः पदच्छेदः तानि प्रथमा बहुवचनम् एकवचन द्विवचन बहुवचनानि प्रथमा बहुवचनम् एकशः अव्ययम् अनुवृत्ति तिङ्गः त्रीणि त्रीणि अधिकारः आकडारात् एका संज्ञा अनुवृत्ति सहितं सूत्रं त्रीणि त्रीणि सुपः एकशः हेलो अनुवृत्ति सहित सूत्रम नो that it is going inside It has gone to 104. 105 actually. We should say 14102, no? This has 1-4 oh okay by mistake I pressed that. Okay, Shamita. Okay, my cursor was there. Yeah, please. 141 and this one anuvritti sutram तानि त्रीणि त्रीणि तिङ्गः एकवचन द्विवचन बहुवचनानि एकशः सूत्रप्रकारः संज्ञासूत्रम् एकवचन संज्ञासूत्रं द्विवचन संज्ञासूत्रं बहुवचन संज्ञा येषां प्रथम मध्यम उत्तम संज्ञाः विहिताः सन्ति ते तिङ् प्रत्ययाः क्रमेण एकवचन द्विवचन बहुवचन संज्ञकाः भवन्ति। प्रत्याहारः तिङ् स्पष्टमेव किल येषां प्रथमं तिप्तस् जी सिप्तस्थ मिप् वस्मस् त आतां च धास् आतां ध्वम् इट् वहि महीम् that sutram is tiptas ji siptasta mip vasmas ta atam cha tas atam dhvam it vahi mahim anin 3-4 68 78 अनेन सूत्रेण ये अष्टादश तिङ् प्रत्ययाः पाठ्यन्ते तेषां क्रमेण एकवचनं द्विवचनं तथा च बहुवचनम् इति संज्ञाः भवन्ति इति अस्य सूत्रस्य आशयः। अष्टादशानां प्रत्ययानां क्रमेण एताः संज्ञाः विधीयन्ते अतः षट् प्रत्ययाः एकां संज्ञां स्वीकुर्वन्ति। स्पष्टमेव right? Yes, okay yes. Please 1 minute. I just saw the samasa by भीमसेन शास्त्री भैमी व्याकरणम संख्या के साथ संख्या का समास ऐसा भवति कथम भवति द्वौ वा त्रयो वा becomes द्वित्राः बहुवचनम् समासान्त प्रत्ययः डच प्रत्ययः भवति डच प्रत्ययः it is Dutch not touch that is what I did दित्वसामर्थ्य टे लोपः भवति so same thing here Dutch इति प्रत्ययः डच इति प्रत्ययस्य यकारः इत्वर्णः टकारः अपि इत्वर्णः दित्वसामर्थ्यात् टे लोपः अत्र टी वर्णः अस्ति अश् तस्य लोपः भवति अतः पंचश प्लस अ पंचश इति प्रातिपदिकं सिद्ध्यति अंडर्स्टैंड yes डच प्रत्यय कुत्र अस्ति डच प्रत्यय कैन सी
सूत्रपाठे डच् प्रत्ययः डच् प्रत्ययः Dutch pratyaya is there in whatever see the sandhi. Where is the Dutch pratyaya? Pratyaya, then second Bhagavana Vedodati Sanya. बहुव्रीघौ संख्येये डच बहुगणात् एतेन डच् प्रत्ययः विधीयते यस्य बहुव्रीहि समासस्य उत्तरपदं बहु तथा बहुगणडतुवति बहुगणडतुवति संज्ञा इति सूत्रमस्ति बहु तथा गुण एतौ शब्दौ विहाय कश्चन संख्यावाचकः शब्दः अस्ति उत्तरपदं तस्मात् गणाभ्यां गम्यमानाभ्यां डच् प्रत्ययः भवति उदाहरणं पश्यतु पंचविंशतिः प्लस दशानां समीपे ये सन्ति बहुव्रीहि द्वौ वा त्रयः वा 3+3 डच् द्वित्वसामर्थ्यात् ति इ लोपः भवति तेन द्वित्र इति अकारान्तशब्दः सिद्ध्यति अकारान्तस्य नामशब्दवत् द्वित्राः तद्वत् 2+10 तत्र अपि द्वित्वसामर्थ्यात् टे लोपः अत्र दशन् शकारस्य लोपः द्विदश इत्युक्ते द्विदशाः represents entity whose count is equal to 2 units of 10 तद्वदेव रूपम्. So this is a sutra. बहुव्रीघौ संख्यैः डच् अबहुगणात् Dirgha has come in that कुत्र because of Bahuvachana, Ditraha, Dvi द्वित्राः plus. बहुवचनं 2 or 3 yes many I mean Okay. बहुव्रीहि definitely many द्वित्राः 2 or 3 तुम्हारे एकं वा द्वि वा तत्रापि तपर् पञ्च प्लस् षट् डच् प्रत्ययेन द्वित्वसामर्थ्यात् टी लोप पञ्चश इति प्रातिपदिकं तस्य रूपं नामशब्दवत् पञ्चशः पञ्चशाः पञ्चशेषु ओके that's fine डच् प्रत्यय सूत्रम् is this is a sutra 5473 डच् प्रत्यय okay continue please. अनेन सूत्रेण ये 18 तिङ्प्रत्ययाः पाठ्यन्ते तेषां क्रमेण एकवचनं द्विवचनं तथा च बहुवचनम् इति संज्ञाः भवन्ति इति अस्य सूत्रस्य आशयः. 18 प्रत्ययानां क्रमेण एताः संज्ञाः विधीयन्ते अतः षट् प्रत्ययाः एकां संज्ञां स्वीकुर्वन्ति. तद् इत्थं षट् प्रत्ययः एकां संज्ञा 18 प्रत्ययानां क्रमेण एताः संज्ञाः का संज्ञा ताः संज्ञाः एकवचन द्विवचन बहुवचनानि अतः कति एकवचन संज्ञक प्रत्ययाः सन्ति षट् परस्मैपदेषु त्रयः आत्मनेपदेषु अपि त्रयः अतः षट् भवतु. देन् एकवचन संज्ञक प्रत्ययाः तिप् सिप् मिप् त थास् इट्. द्विवचन प्रत्ययाः
He's telling thus, thus, was, atam, atam, vahi. Bahuvachana pratyaha ji, tha, mas, ja, dvam, mahing. Okay. Ting pratyayanam vibhajanam. Vibajanam. Okay. Vibhajanam. Tiptas ji, siptasta, mip, vasmas, ta, atam, ja, tas, atam, dvam, it, vahi, mahi. 3, 4, 78. Yes. Anena sutren. Anena 78. Samskrute. 78. Ashta. Mm. Sapta. Yes. That's Ashta. Yes. Saptati. Saptati. Ashta Saptati Tama Sutram. Tritiya-adhyayasya Chaturtha-padasya Ashta Saptati Tama Sutram. Okay. Anena Yes. sutrena ahatya ashtadasha ting pratyaha patitaha santi. Etesham eva ting pratyayanam laha parasmai padam 1499. 99. नवनवति Atava. एकोन ekona shatam. Yes. इत्यस्मात् आरभ्य तान् एकवचन द्विवचन बहुवचनान् एकशः 14102 means 2 अधिक शतम्. Not do. द्वे sorry Hindi. 2 अधिक शतम् द्वि-अधिक एकशतम्. इति यावत् चतुर्भिः सूत्रैः भिन्नाः संज्ञाः दत्ताः सन्ति. इति यावत् चतुर्भिः सूत्रैः भिन्नाः संज्ञाः दत्ताः सन्ति. Understand? So 3, 4, 78 tiptasi ete, that is ting pratyas. Then laha parasmai padam ting pratyayanam laha parasmai padam iti arabhya 1499, 1400, 14101 and 14102. 4 sutras. Don't look for 4 sutras here. Chaturbhigi sutraihi 1499, 1400. 1400 is laha parasmai padam tanganau atmane padam 1400. Then 14101 tingas trinity patam madhyamotamaha 14102 tani ekavachana dvivachanani bahuvachanani anekashat. Chaturbhigi sutraihi भिन्नाः संज्ञाः दत्ताः सन्ति. By these 4 sutra, परस्मैपद संज्ञा, आत्मनेपद संज्ञा, प्रथम मध्यम उत्तम पुरुष संज्ञाः तथा एकवचन द्विवचन बहुवचन संज्ञाः अपि. Different names are given. 4 संज्ञाs are given for each pratyaya. I mean, not each Each pratyaya. sutram. 4 sangyas are given for not 4 sangyas are given for the same pratyaya. 4 sangyas are given and pratyas therefore will get the sanya etataha etadrshaha bhavanti. Yes. Tip. Parasmai padam plus prathama purushah ekavachanam. I think this is one is enough. Same thing alone. Tip pratyasya sanya asti prathama parasmai pada pratyaha tena sutrena laha parasmai padam. Laha parasmai padam sutrena tip pratyasya parasmai pada sanya prathama purushaha iti sanya tena sutrena tingaha trini prathama madhyamottamaha ekavachana sanya etena tani ekavachana dvivachana bahuvachana ekashaha sutrena ekavachana sanya tadvateva anyesham pratyayanam. Right? Yes. This is simple. You can skip this. Okay. Anena prakarena प्रत्येकं प्रत्ययस्य पृथक् रूपेण निर्देशः कर्तुं शक्यते. सूत्रे
एकशः इति शब्दस्य प्रयोजनम् सूत्रे विद्यमानः एकशः इति शब्द एकैकं पदम् अस्मिन् अर्थे प्रयुक्तः अस्ति एकशः इति तद्धितान्तरूपम् एकशः बहुशः प्रायशः एकैकम् ईच वन इंडिविजुअल इति one अस्मिन् अर्थे प्रयुज्यते so okay ekashah means each one each one the tadita word that's a cha pratyaya in tadita 5-4 section 5-3 I think 5-3 okay तिङ् प्रत्ययाः एकैकं one by one इत्यर्थः एकवचन द्विवचन बहुवचन संज्ञकाः भवन्ति इति अस्य आशयः different from the previous one त्रीणि प्रथम मध्यम उत्तमाः किन्तु अत्र एकैकम् each one तिङ् तिप् एकवचनं तस् द्विवचनं जि बहुवचनं सिप् एकवचनं तस् द्विवचनं थ बहुवचनं एकैकम् एकशः one by one we'll get the संज्ञा in turn okay that's why एकशः अस्य शब्दस्य किं प्रयोजनं not त्रीणि एकैकं पदम् एकैकं पदम् एकैकं एकैक प्रत्ययस्य एकैकम् इति तिङन्तप्रत्ययः एकैकम् एकवचन द्विवचन लघुवचन संज्ञकाः भवन्ति तदर्थमेव अस्य शब्दस्य प्रयोगः कृतः एकशः one by one not त्रीणि not त्रिकम् one by one okay then सूत्रे तानि इति शब्दस्य प्रयोजनम् प्रकृतसूत्रे विद्यमानः तानि इति शब्दः स्पष्टता प्रतिपत्त्यर्थः अस्ति प्रतिपत्ति means knowledge for clear knowledge clear understanding what this read अनेन शब्देन इदं स्पष्टीभवति यत् पूर्वसूत्रेण येषां प्रत्ययानां प्रथमः मध्यमः तथा च उत्तमः एताः संज्ञाः उक्ताः सन्ति तेषाम् एव प्रकृतसूत्रेण अग्रे प्रकृतसूत्रेण अग्रे एकवचनं द्विवचनं तथा च बहुवचनम् इति संज्ञाः विधीयन्ते so tani is referring to the pratyas which are assigned pratama purushah madhyama purushah uttama purushah before so among those pratamah madhyamah uttamah ekashah ekaikasya so pratama purushah tiptasji tatra ekaikam first one ti प्रत्ययस्य एकवचन संज्ञा तस् प्रत्ययस्य द्विवचन संज्ञा जी प्रत्ययस्य बहुवचन संज्ञा तानि इति युक्ते तानि by the शब्द what is referred to तानि is सर्वनाम शब्द तत् शब्दस्य बहुवचन रूपं प्रथमा विभक्तिः तानि तत् शब्दस्य तेन कस्य अभिधानं भवति पूर्वसूत्रे ये प्रत्ययाः येषां प्रत्यय तिङ् प्रत्ययानां याः संज्ञाः उक्ताः ताः एव तानि referring to the pratyas which are mentioned in the previous sutra pratamah madhyamah uttamah so tani tesham eva those alone here is given a sanya ekavachanam dvivachanam bahuvachanam ekashah understand so tani referring to spashtata pratipatyartah for clear understanding tani is used by this word purva sutra and the purva sutra yesham pratyayanam संज्ञाः उक्ताः तिङ् प्रत्ययानां प्रथम मध्यमः उत्तमः तेषाम् एव those alone that is why tani is used okay then kashika
तानि एकवचन द्विवचन बहुवचन संज्ञानि भवन्ति तानि कानि येषां प्रत्ययानां याः संज्ञाः उक्ताः पूर्वसूत्रे तानि Okay. एकश एकैकं पदम् एकशः is equal to एकैकं एकैकं पदम् each one. तिबित् एकवचन तिप् इति एकवचनं Yes. तस् इति द्विवचनं जी इति बहुवचनं एवं सर्वत्र The same way एकवचन everywhere also evam sarvatra. Okay. Need not be repeated. Same thing for other. एकवचन द्विवचन बहुवचन प्रदेशाः बहुषु बहुवचनम् इत्येवम् आदये आदयः So संज्ञा प्रदेशः बहुवचन संज्ञा तत्र बहुषु बहुवचनम् already we have seen बहुत्व विवक्षिते बहुवचन प्रत्ययाः भवन्ति. So संज्ञा प्रदेश बहुवचनम् सिद्धान्त कौमुदी सिद्धान्त कौमुदी 2161 Okay. एक Oh, you want to say the number? Okay. no Right. त्रिंशत् so एकाधिक त्रिंशति Trimshat, not 30, 60. 60 61 so एकषष्ट्यधिक शतं शतोत्तर द्विसहस्रम् एकषष्ट्यधिक एकशतोत्तर द्विसहस्रम् सहस्रतम सूत्रं सिद्धान्त कौमुद्याम् पठतु. लब्ध प्रथमादि संज्ञानि तिङ्गस् त्रीणि वचनानि प्रत्येकम् एकवचनादि संज्ञानि स्युः. स्पष्टमेव लब्ध इति पदेन किम् उक्तम्? प्रथमादि संज्ञानि लब्धानि पूर्व सूत्रे तदेव तानि इति पदेन अस्मिन् सूत्रे अत्र उक्तम् अस्ति. तानि इति पदेन किम् उक्तम्? पूर्वसूत्रे ये संज्ञाः याः संज्ञाः उक्ताः तेषां तानि एव प्रथम एकवचनं द्विवचनं बहुवचनम् इति तानि एव एकवचनं द्विवचनं बहुवचनम् इति संज्ञाः तानि भवन्ति इति. लब्ध प्रथम संज्ञादि कंपेयर विथ काशिका सेम तानि नॉट काशिका हियर अत्र तानि इति शब्दः स्पष्टता प्रतिपत्त्यर्थः. शब्देन पूर्वसूत्रेण येषां प्रत्ययानां प्रथमः मध्यमः उक्ताः तेषाम् एव तानि. And Siddhanta Kaumudi nicely says labda संज्ञकानि प्रथम मध्यम उत्तम संज्ञकानि संज्ञानि प्रथमादि संज्ञानि त्रीणि that is तानि वचनानि प्रत्येकम् each one प्रत्येकम् एकशः is one by one एकैकम् अथवा प्रत्येकम् same meaning only. You can use एकशः प्रत्येकम् अथवा एकम् प्रत्येकम्. एकशः is equal to प्रत्येकम् one by one. Not group of three. Group of three for
पुरुषसंज्ञा एकम् एकं फॉर वचनसंज्ञा लघुसिद्धान्तकौमुदी तदपि सेम् प्रथमादिसंज्ञा लब्धप्रथमादि संज्ञानि थिंग्स त्रीणि प्रत्येक एकवचनादि संज्ञानि स्युः अग्रिमसूत्रं किं पार्वती? We have seen Bahushu, Bahuvachanam already we have seen. Ji. After that, विभक्तिश्च विभक्तिः इति संज्ञा येषां संज्ञा विभक्तिः this one we have संज्ञा seen. Ji. Dvekayo Dvivachane Ekavachane 28th. You have done, right? Both we have done. We have done 141. विभक्तिश्च 14104 सुप्रत्ययानामपि विभक्तिसंज्ञा अस्ति तिङ् प्रत्ययानामपि विभक्तिसंज्ञा 14104 विभक्तिश्च चकारात्. It is the name is given for supratyas also. Supah anuvrittihi api asti. Please read. Vibhaktischa Padachchedaha Vibhaktihi Prathama Ekavachanam cha. Why cha, importance of cha? तिङ् प्रत्ययानां पुरुषसंज्ञाः दत्ताः वचनसंज्ञाः च इति उक्ते तेषां यद्यपि आकारात् एका संज्ञाधिकारे वर्तते चकारात् प्रत्ययानाम् अन्या एका संज्ञा अपि अस्ति सा विभक्तिः तदर्थमेव चकारः समुच्चयार्थ अनुक्तसमुच्चयार्थ चकार that meaning is there. Okay. Chakara also. Yes. Then Anuvrittihi Tingaha 14101, Trini 14101, Trini 14101, Supaha 14103. Then Adhikaraha Akadarat Eka Sanya 141. Anuvritti Sahitam Sutram Supaha Tingaha Vibhaktihi cha. So Sutra Prakaraha Sanya Sutram Vibhakti Sanya. Suprateyaha ting prateyaha cha vibhakti sanyakaha bhavanti. Spashtameva, right? Yes. Anuvritti is tingaha trini coming as anuvritti 1410, and supaha also from the immediate previous sutra. Supaha also suprateyaha api. Supratyyanamapi vibhakti sanya, tin pratyanamapi vibhakti sanya. And one more place also we have vibhakti sanya, where in Tadita section 5.3, which we saw some 5.3 section, there also we have vibhaktihi, that na vibhaktau tusmaha pragdisho vibhaktihi. You can see this is a vibhakti sanya 5.3.1. Prag iti, that disha up to the word, the disha in the sutra, that's adhikara, prag disha, vibhakti sanya bhavanti. Itah param 5.3.26 iti yavat, that is 25 sutras. Ye pratyayaha patyante te vibhakti sanyakaha bhavanti. They also enjoy vibhakti sanya. Like tasal, udaharanartham, tasal pratyayasya tasal pratyayah vibhakti sanya tasal traha iti ete sarve iti ete vibhakti sanyakaha yuhu. Right? Yes. Right. So 3 places. But anyway, now 2 places we know. Please read. Pratyaharaha sup su aujas autshas ta bhyam bhis nge bhyam bhyas ngasi bhyam bhyas ngas os ni os sup ting pratyaha tiptas jisip dhastha mip vasmas ta atam jha thas atham dhvam it vahi mahing. Deva Uttamatra. Oh, don't read again. It's the same thing. It's difficult to read also. 412. Yes. 412 iti sutrena pathitanam ekavimshatehe supratyyanam tatha cha tiptas ji iti 3478 iti sutrena vihitanam ashtadashanam ting pratyanam
त्रिकं त्रयाणां सङ्घं कृत्वा प्रत्येकं समूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा दीयते इति अस्य सूत्रस्य आशयः। तद्यथा सुप्रत्ययानां विभक्तिसंज्ञा सु औजस् इति प्रथमसमूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा भवति। एतेषाम् एव निर्देशः प्रथमा इति संज्ञया अपि क्रियते। Therefore, प्रथमा विभक्तिः प्रथमा विभक्ति प्रत्ययः सु औजस् विभक्ति संज्ञा अपि अस्ति and प्रत्ययानां निर्देशः प्रथमा इति संज्ञया अपि क्रियते। एतेषाम् एव निर्देशः, this alone is nirdeshah is denoted, it indicated by the word pratama. Therefore prathama vibhakti we use. संज्ञाद्वयम् अत्र अस्ति विभक्ति। No, sanya is not, pratama is not a sanya. Pratama purushah, no, pratama purusha, madhyama purusha, uttama purusha only for विभक्तिस्। pratama is not a sanya. Okay. Pratama purusha sanya asti, not vibhakti. एतेषाम् एव प्रथमा इति संज्ञया अपि, प्रथमा इति पाणिनिमहर्षिणा न उक्तं, किन्तु प्रथमा इति अस्माभिः प्रयोज्यते। प्रथमा विभक्तिः, सु औजस् विभक्तिः, अम् औजस् विभक्तिः, ताभ्यां बिस् विभक्तिः, किन्तु प्रथमा इति संज्ञया अपि अस्माभिः क्रियते। प्रथमा विभक्तिः, द्वितीया विभक्तिः, न तु पाणिनिमहर्षिणा उक्तः किल प्रथमा इति। किन्तु यद्यपि न संज्ञा प्रकरणे न उक्तः, किन्तु विभक्ति प्रकरणे उक्तः, तत्र उक्ताः एव किल। चतुर्थी संप्रदाने तृतीया अन्यतरस्यां द्वितीया पंचमी भयेन षष्ठी शेषे। Is there or not? Yes. So what does it mean tatra षष्ठी शेषे अथवा तृतीया द्वितीया तृतीया अन्यतरस्यां? What is this तृतीया? तृतीया समासे तृतीयार्थे और तृतीया तत् प्रकृता समास, तृतीया च होस् छन्दसि, तृतीया विधीयते। This संज्ञा प्रथमा प्रातिपदिकार्थ लिंग परिमाणवचने प्रथमा। Okay, that it प्रातिपदिकार्थे प्रातिपदिकार्थ लिंगवचन परिमात्रे प्रथमा इति प्रथमा विभक्तिः, प्रथमा इत्युक्ते प्रथमा विभक्तिः। Depending on the context, we have to take the meaning of those prathama. Yeah, prathama syat. What is prathama? Prathama iti vibhaktihi. Prathama, dvitiya, tritiya, chaturthi iti api kriyate. But prathama iti संज्ञा न यद्यपि न प्रथमा द्वितीया इति यद्यपि न उक्तः, तथापि प्रथमा द्वितीया इति तृतीया इति अपि क्रियते, निर्देशः क्रियते। Therefore, su just prathama vibhaktihi. Okay, this is not given by Panini Maharshi directly, but he has used his words, the sutra, 2 or 3 sections, right? Okay. So, therefore, the prathama meaning, what is that prathama in that sutra? Pratipadikata linga parimana vachane prathama vibhaktihi. Similarly, dvitiya, nana, suppose vina tritiya, anyatarasyam dvitiya. Karmani dvitiya. Dvitiya iti, what is dvitiya? Dvitiya vibhaktihi. An interesting point. Right. Similarly, tritiya, chaturthi iti. Am aujas iti
अमोजस् इति द्वितीयसमूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा भवति एतेषाम् एव निर्देशः द्वितीया इति संज्ञया अपि क्रियते टाभ्यां भिस् इति तृतीयसमूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा भवति एतेषाम् एव निर्देशः तृतीया इति संज्ञया अपि क्रियते ङेभ्यां यस् इति चतुर्थसमूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा भवति एतेषाम् एव निर्देशः चतुर्थी इति संज्ञया अपि Same ever. Okay, can ditto. So you can see प्रत्येकं प्रत्ययानां विभक्ति संज्ञा अस्ति उदाहरणार्थं तृतीयसमूहे ये प्रत्ययाः विद्यन्ते तेषां नाम तृतीया इति तृतीया referring to the group of the pratyas, the group of three pratyas, tritiya iti. But vibhakti sanya is assigned to each pratyaya. Tritiya samughe vidyamanam pratyayanam vibhakti sanya pratyekam sabesham pratyayanam. Kintu samugasya nama tritiya samughe vidyamananam pratyayanam vibhakti sanya. Tritiya samuhasya vibhakti sanyakasya samuha sanya. That is together it is called by the name Tritiya. Right? Yes. But it is not Uktam by Panini Maharishi, but it is used. The names are used. Tritiya Pratama iti. So, therefore we have to understand. That is, even though not Sanya is not defined, Tabhyam bis iti etesham प्रत्ययानां समूहा इति प्रत्यय समूहानां नाम तृतीया इति यद्यपि न उक्तं तथापि तृतीया इति पदेन तृतीया इति संज्ञया तेषामेव ताभ्यां बिस् इति तेषां प्रत्ययानाम् एव निर्देशः भवति किल अति अवगन्तव्यम् यद्यपि तत्र तृतीया विभक्ति प्रत्ययः इति यद्यपि संज्ञा सूत्रेण न उक्तः तथापि ज्ञातव्यम् कथम् इति चेत् द्वितीयाध्यायस्य तृतीयपादे प्रथमा द्वितीया इति एते शब्दाः तत्र वर्तन्ते एव तेन तृतीया प्रातिपदिकलिङ्गपरिमाणवचने प्रथमा द्वितीया तृतीया होश्छन्दसि पंचमी भयेन षष्ठी शेषे चतुर्थी संप्रदाने इति तत्र विभक्ति तत्र प्रत्ययानां समूहस्य नाम तत्र उक्ताः प्रथमा द्वितीया इति प्रथमा इति कस्य प्रथमा विभक्ति संज्ञा कस्य प्रथमा विभक्ति संज्ञा न तु कस्य केषां प्रथमा विभक्ति इत्युक्ते प्रथमा विभक्तिः तु एव प्रथमा विभक्तिः वा न सु औ जस् इति समूह प्रत्ययत्रयं तेषां नाम एव प्रथमा विभक्तिः समूहस्य नाम that has not been defined but we need to understand that is yes okay so तद्वदेव सप्तमी विभक्ति please read सूचना अत्र निर्दिष्टाः प्रथमा इत्यतः सप्तमी इति संज्ञाः केन अपि विशिष्टेन सूत्रेण न विधीयन्ते परन्तु पाणिनिना स्वयमेव प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा 2-3-46 कर्मणि द्वितीया 2-3-2 इत्यादिषु सूत्रेषु कृतः अस्ति अतः एतानि नामानि व्याकरणशास्त्रे संज्ञारूपेण एव स्वीकृताः सन्ति स्पष्टमेव this is what we said right yes what you explained now that is given Suchana has given this names are not given by Panini Maharishi but in the Vyakarana Shastram etani namani sangyarupena vikrutaha so don't suppose if anybody has if you have some question and answer pratama where it is defined not defined it is
accepted. It is a sanya. That's it. You can't look for that sutra in the sutra part. What is Pratama? When Pratama Vibhakti will be ordained, that is given. 2, 3. But Pratama Dvitiya iti sanya na tatra sanyaha na uktaha. It avagatamyate sanya vibhakti sanyakaha. Vibhakti sanyaka pratayaha. So just tesham eva nama Pratama Dvitiya iti trikam, group of 3. Yes. Pratyek, that prataya trayam. Trini, that you can group 3. So just Pratama Vibhakti. So Suprattayanam Trini. So we have to make like that. Suprattayanam, but Trini. Supaha Trini. Then we have to say Pratama, Dvitiya, Tritiya, Chaturthi, Panchami, Shashti, Saptamyaha. We have to make one sutra. Instead of Something Tingaha. is there like Supaha Trinity. No, that is the same name. Ah, Supaha, that Pratama, Ekavachanam, Dvivachanam, Bhagavachanam. Supaha iti previous sutram, next sutram. Okay. Tatra Supaha. Supaha, the word, it's anuvritti of Ekavachana, Dvivachana, Bhagavachanani. Supratyasya Ekavachana Sanya. The Sanya is applicable not only for thing, it's also for, therefore Supaha is there. What I'm saying is this, like this sutra, Supaha, Trini. Then we have to make Pratama, Dvitiya, Tritiya, Chaturthi, Panchami, Shashti, Saptamyaha. We have to understand like that something. Okay. There's some logistics. Not Yes. said, but it is understood. Okay. Then let's continue. So Supaha, the word is there, as sutra that has got the anuvritti of Ekavachanam, Dvivachanam. But Sanya is there for Supratyas also, right? Not only for Ting Pratyaya. Okay. That's why Supaha is there. Yes. And Eta- Supaha coming as anuvritti for this sutra, therefore Supratyas enjoy Vibhakti Sanya also. Okay. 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 Yeah. एताः संज्ञाः पाणिनेः प्राक् विद्यमानाः आचार्याः अपि प्रयुञ्जते स्म तेभ्यः एव पाणिनिना एताः स्वीकृताः सन्ति इति सिद्धान्तकौमुदीकारः अस्मिन् सन्दर्भे स्पष्टीकरोति. Clear. So these are used by Prachina Vaiyakarana. So same Sanya without explaining Panini Maharishi also uses, taken for granted. Yes. Yes. तिङ् प्रत्ययानां विभक्तिसंज्ञा तिप्तस्झि इति प्रथमसमूहे विद्यमानानां प्रत्ययानां विभक्तिः इति संज्ञा भवति. एतेषाम् एव निर्देशः तिङस्त्रीणि इति 14101 इति सूत्रेण प्रथमः इति संज्ञया अपि कृता अस्ति. So this, Yes. all these will get a Vibhakti Sanya. That's it. Already we know this. Then Prathamaha, Madhyamaha, Uttamaha, and all will get Vibhakti Sanya. Tingaha api Okay. Vibhakti Sanya. Bhavati. Tinganam api Vibhakti Sanya asti. Okay. सूचना यद्यपि भाषायां व्याकरणस्य सन्दर्भेण विभक्तिः इति संज्ञा केवलं सुप्रत्ययानां कृते एव प्रयुज्यते तथापि व्याकरणशास्त्रे तिङ् प्रत्ययानाम् अपि विभक्तिः इत्येव संज्ञा भवति. सुपन् तिङ् मध्ये अपि विभक्तिः इति संज्ञा भवति. सुप्रत्ययानां विभक्ति संज्ञा प्रसिद्धा एव व्याकरणशास्त्रे किल. निश्चय. तिङ् प्रत्ययानां किमर्थं विभक्ति संज्ञा दत्ता. तिङ् प्रत्ययानां न विभक्तौ तुस्माः अस्ति किल. विभक्ति संज्ञक प्रत्ययानां न विभक्तौ तुस्मः इति लोपनिर्देशक संज्ञा न भवति. संज्ञा अतः एव सिप्तस्तसकारः न तु अलन्त्यम् इति सूत्रेण इत् न भवति. भवति चेत् तस्य लोपः भवति. भवति भवतः न भवति. भवति भवता भवति किल रूपम्.
हाँ सकारः अन्त्यसकारः अन्त्यसकारस्य न तु न इत्संज्ञा निषिद्ध्वा न विभक्तौ तु स्मः विभक्तिसंज्ञा अस्ति तस् प्रत्ययस्य अतः अन्त्यसकारः इत् न भवति अतः लोपः न भवति तेन एव सजुषोरुसूत्रेण ऋत्वम् अनन्तरं विसर्गः भवति किल यस तस्य प्रयोजनं तत्र एव इति प्रकरणे एव द्रष्टुं शक्यते विभक्तिसंज्ञकस्य भवति संज्ञायाः प्रयोजनं तिङ् प्रत्ययानां कृते रैट् केषाञ्चन तद्धितप्रत्ययानामपि विभक्तिसंज्ञा अष्टाध्याय्यां तद्धितप्रकरणे विद्यमानाः प्रायेण 20 तद्धितप्रत्ययाः प्राग्दिशो विभक्तिः 531 इत्यनेन विभक्तिसंज्ञकाः भवन्ति एते प्रत्ययाः तिङ्संज्ञकाः उत सुप्रसंज्ञकाः न सन्ति अतः तेषां प्रकृतसूत्रेण विभक्तिसंज्ञा नैव सम्भवति अतश्च तेषां विभक्तिसंज्ञाविधानार्थं प्राग्दिशो विभक्तिः 531 इति सूत्रं निर्मितम् अस्ति तत्रापि एतदेव कारणम् अन्त्यसकारस्य अथवा मकारस्य लोपः न भवति इत्संज्ञा न भवति अथवा लोपः न भवति इत्यसकारस्य यथा तसल् प्रत्ययस्य तस् एव सकारः न तु इत्संज्ञकः अस्ति एतावत् 531 just we saw right so 3 place तत्र तद्धित प्रत्ययः 4176 तद्धिताः 4176 आरभ्य पंचम अध्यायस्य अन्तिमपादस्य अन्तिमसूत्रपर्यन्तं तद्धिताः एव ये प्रत्ययाः उक्ताः ते सर्वे तद्धिताः अतः न तु तेषां तिङ् संज्ञा नास्ति सुप् संज्ञा अपि नास्ति अतः तद्धितप्रत्ययानामपि विभक्तिसंज्ञा अस्ति इति ज्ञातुं शक्यते 531 अत्र एव विभक्तिः इति उक्तमस्ति तत्र केषाञ्चन प्रत्ययानां विभक्तिसंज्ञा तत्र तेन किं भवति न विभक्तौ तु स्मः विभक्तिसंज्ञा अस्ति अतः न विभक्तौ तु स्मः इति सूत्रेण इत्संज्ञा न भवति अतः लोपः न भवति तदर्थमेव तत्र एषा संज्ञा दत्ता प्राग्दिशो विभक्तिः अन्यकार्यमपि भवति एव एतत्तु वयं जानीमः इट्स् संज्ञा काशिका त्रीणि इत्यनुवर्तते त्रीणि इति अनुवर्तते त्रीणि विभक्तिसंज्ञाश्च भवन्ति सुपस्तिङ्गश्च सुपः तिङ्गश्च विभक्तिप्रदेशाः अष्टन आविभक्तौ 7 to 84 इत्येवम् आदयः अष्टन आविभक्तौ एतत् सूत्रं दृष्टम् अस्माभिः सुबन्तप्रकरणे अष्टन् शब्दस्य प्रक्रियायां you remember मर्यते किम् आदेशः will come अष्टन् शब्दस्य रूपद्वयमस्ति yes or no no yeah that is there but even ashtan nakaranta shabdasya so we can see shabdamanjari 2 forms are there rasva ashta dirgha ashta right is there 2 so ashtan shabdasya a vibhaktau ashtanah vibhaktau ashtan shabdasya haladau vibhakti prate pare vikalpena optionally that is why we have 2 forms अष्टाभिः अथवा अष्टभिः 2 forms right yes 2 forms अष्टन आविभक्तो I think haladi coming as anuvritti because ach is covered by some other so alada vibhakti pratyaye pare purva I think can see idasaha now this is one and rayo hali not this one Alaha coming as anuvritti from previous sutra. I have to check that from where it comes. Alaha, alado pratyaye pare. Aladi vibhakti pratyaye pare.
रूपं भवति अष्टाभिः अथवा अष्टभिः Like Panchami Vibhakti, Tritiya Vibhakti. In Two to Prathama five Vibhakti are there. becomes Ashtana or Ashta. Ashtana, this is I think Ashtana Dirghata. That is Ashta not, and no, Ashto is that's not that one. Ashtan, Prathama Vibhakti also two forms we saw. yes. I forgot also how it gets. But this forms Ashtana Vibhakta Visa. Sanya Pradesha, this is one place. Similarly, Nad Vibhakta Tusmaha, Anya Pradeshaha. Vibhakti, इति विभक्ति संज्ञायाः इति प्रयोजनं प्रदेशाः Where it is used. प्रदेशः द्रष्टुं शक्यते अष्टना विभक्तौ न विभक्तौ तु स्मः प्राग्दिशो विभक्तिः तत्रापि विभक्तिः अस्ति इति बहुत्र स्थलेषु द्रष्टुं शक्यते विभक्ति संज्ञा भवतु अग्रिमसूत्रं किम् युष्मदीपपदे I think we will see this in the next class. Dhanyawad Haji. Yoga classes. Yes, I know. That's why I stopped it. Otherwise, I would have continued this. Thank you. Om Then, yes, sir. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवाद शिवजी. Dhanyawad Haji.